ॐ विश्वानि देव सवितर्दुरितानि पराशुव जदभद्रं तन्न आशुव। अद्यतनीयः पाठः इन्द्रसूक्तस्य 14 मन्त्रः। इदं सूक्तं ऋग्वेदात् संकलितं वर्तते। द्वितीयमण्डलस्य 12 सूक्तम् अस्ति। अस्य सूक्तस्य 2 मन्त्रौ अवशिष्येते। तौ एव मन्त्रौ इदानीं वर्तेते। इन्द्रः कथं पूज्यः, कथं स्तुतियोग्यः इति बहुधा चर्चितम्। इदानीमपि यः शृण्वन्तमवति, यः पचन्तं, यः शंसन्तं, यः शशमानमूति, यस्य ब्रह्मवर्धनं, यस्य सोमो, येष्येदं राधः स जनास इन्द्रः। यः शृण्वन्तम् अवति, यः पचन्तं, यः शंसन्तं, यः शशमानम् ऊति, यस्य ब्रह्मवर्धनं, यस्य सोमः, यस्य इदं राधः स जनास इन्द्रः। जह शृण्वन्तम् अवति, यह कह तो जह भगवान इंद्रः। ऋग्वेदे इंद्रः सर्वशक्तिमान वर्तते। स इंद्रः शृण्वन्तं यजमानम् अवति। शृण्वन्तम् इत्युक्ते किम्? अभिशवं कुर्वन्तं, सोमाभिशवं कुर्वन्तं। यतोहि निरुक्ते एकः मन्त्रः उदाहृतः, यत्र तो असुराणां पत्नी नारदं प्रति वदति यत् हविर्भिरेके स्वरितः सचन्ते शृण्वन्त एके सवनेषु सोमम् हविर्मदन्त उत दक्षिणाभिर्निजिह्मान् यन्त्यो नरकं पताम। इत्यत्र नेत न इति उपनिपातद्वयस्य कृते अयं मन्त्रः उदाहृतः वर्तते। हविर्भिरेते भिरेके स्वरितः सचन्ते शृण्वन्त एके सवनेषु सोमम् हविर्मदन्त उत दक्षिणाभिर्निजिह्मायन्त्यो नरकं पताम। बहुभिः प्रकारैः जनाः स्वर्गं गच्छन्ति। हविर्भिरेके स्वरितः सचन्ते शृण्वन्त एके सवनेषु सोमं शचिर्मदन्त उत दक्षिणाभिर्निजिह्मायन्तः नरकं पताम। इत्यत्रापि यज्ञस्य अनेकानि कर्माणि प्रशस्तानि विद्यन्ते। यज्ञे बहुविधानि कर्माणि भवन्ति। प्रथमं तावत् सोमयागे सोमाभिषं कर्म प्रतिष्ठितं कर्म वर्तते। तत्र सोमस्य संस्काराय सोमस्य कुट्टनं दशदुपलाभ्यां भवति। पुनश्च अनेके संस्काराः सम्पद्यन्ते। तस्मात् यः भगवान इंद्रः शृण्वन्तम् अवति अवपालने रक्षणे, यः भगवान इंद्रः सोमाभिषवकर्तारं यजमानम् अवति पालयति रक्षयति। यः पचन्तम् अनन्तरं हविर्यागः, हविर्यागे पाकः भवति।
यः पचन्तं पुरोडासादीनि हविंसि पचन्तं यजमानम् अवति। अवति इति क्रियापदस्य सर्वत्र व्यवहारः। यः संसन्तं तृतीयं कर्म, यः संसन्तं आत्मरक्षार्थं यज्ञे अनेके मंत्राः भवन्ति। यत्र स्तोत्रस्य शस्त्रस्य उच्चारणं श्रूयते तत्र संसन्तं शस्त्राणि संसन्तं यश्च शशमानं स्तुतिकर्तारं, यश्च शशमानं स्तुतिकर्तारं अवति स्तोत्रं कुर्बानं रक्षति। अयं भावः स भगवान इंद्रः यो हि सोमाभिषव कर्म श्रद्धया विदधाति संपादनं करोति तस्य संरक्षणं साक्षात् परमेश्वरः इंद्रः एव करोति। तस्मात् साक्षात् ऋग्वेदो ब्रूते यः शृण्वन्तम् अवति, यः पचन्तम् अवति, यः संसन्तं यः शशमानमूति, ससमानम ऊति ऊतये रक्षणाय तत्परो वर्तते। स्वरक्षाय संसन्तं जह ससमानम अवति स्तोत्रं कुर्बानं रक्षति। यस्य ब्रह्मवर्धनं यस्य सोमः यस्य इदं राधः स जनास इंद्रः। सामान्यः इंद्रः नास्ति किं यस्य ब्रह्म ब्रह्म परिवृढं श्रुततः ब्रह्म परिवृढं स्तोत्रं विस्तृतं संपूर्णं दीर्घं स्तोत्रं ब्रह्म वर्धनं वृद्धिकरं भवति। यत्र इंद्रस्य कृपा नास्ति तस्मिन् यज्ञे आदौ एव तो विघ्नः आपतति। तस्मात् भगवान इंद्रः यजमानस्य स्तोत्रं शस्त्रं तथा च वेदपाठादिकं श्रुत्वा तस्य संरक्षणाय तत्परो जायते। यस्य ब्रह्मवर्धनं यस्य ब्रह्म परिवृढं स्तोत्रं वृद्धिकरं भवति। यस्य सोमः यद्यपि सोमस्य या लता वर्तते तस्य संस्कारेण सोमाभिषव कर्मणा रसाः बहु न संपद्यन्ते तथापि वृद्धिकरः रसः इति मन्ये। यतो हि अनेकानि बहुविधानि जलानि दुग्धानि अन्यानि च द्रव्याणि तत्र मिश्रीक्रियन्ते। तस्मात् यस्य ब्रह्मवर्धनं यस्य सोमः वृद्धिकरं भवति क्षयः न जायते न हानिर्जायते। यस्य इदं राधः समृद्धिः राधसा समृद्धौ यस्य इदं राधः समृद्धिकरं पुष्टिकरं भवति। सर्वं यज्ञे यद् पुरोडासादिकं सोमादिकं वर्तते तत्र सर्वत्र वृद्धिरेव भवति। स वृद्धिकर्ता स यज्ञस्य पूर्णकर्ता भगवान इंद्रः इति श्रूयते। तस्मात् तादृशस्य इंद्रस्य प्रार्थना याज्ञिकैः अवश्यमेव कर्तव्या। अयं भावः यः क्वापि विश्वस्मिन् यज्ञं यागादिकं सोमाभिषव कर्म संपादयति स्तोत्रं वा पठति वेदपाठं वा श्रावयति तत्र सर्वत्र असौ भगवान् परमेश्वरः इंद्रः संरक्षकः तस्य यजमानस्य कृते श्रूयति। न तत्र क्वापि हानिः इति प्रोक्तः। तस्मात् ऋषि ग्रीष्मदः ब्रूते स इंद्रः हे जनाः स इंद्रः भवति स इंद्रः वर्तते। इदानीम् अस्य सूक्तस्य अन्तिमः मन्त्रः
यः सुन्वते पचते दुध्र आचिद् वाजं दर्दर्षि स किलासि सत्यः वयं त इन्द्र विश्वः प्रियासः सुवीरासो विदथमा वदेम। यः सुन्वते पचते दुध्र आचित् वाजं दर्दर्षि स किलासि सत्यः वयं त इन्द्र विश्वः प्रियासः सुवीरासो विदथम आवदेम। यः सुनुवते साक्षादत्र इदानीं ऋषि साक्षात्कृतम् इंद्रं प्रतिब्रूते। पूर्वमेव बहुधा प्रोक्तं यत् इंद्रादिदेवैः सह ऋषीणां पारिवारिकः कश्चित् सम्बन्धः आसीत्। सद्य एव ऋषेः आवाहनं श्रुत्वा मंत्रादिकं श्रुत्वा आवाहने कृते सति सद्य एव सा देवता उपस्थितो भवति स्म। इदानीं स इन्द्रः साक्षात् तत्र आगतः वर्तते। तम् इन्द्रम् उद्दिश्य ऋषि ब्रूते, हे इंद्र, यः दुर्धरः सन् सुनुवते। हे इंद्र, यः दुर्धरः सन् असह्यो हि भवन् दुर्धरः सन् ग्रीष्मदः साक्षात् ब्रूते। यः दुर्धरः यस्त्वं दुर्धरः दुर्धर्षवः शत्रूणां कृते न कश्चित् अपि इंद्रं जेतुं समर्थो भवति। अस्मिन् विश्वे नास्ति तादृशः वीरः, तादृशी शक्तिः यः इंद्रं प्रति गच्छेत्, इंद्रं तो पराजयितुं समर्थो भवेत्। इंद्रः विश्वस्य जेता वर्तते। तस्मात् यः सुन्वते पचते दुध्र आचित्, चित् इति निपातः। यः सुन्वते सोमाभिषं कुर्वते पचते पुनः स एव भावः हविपुरोडासादीन् हविंसि वते तद्वते यजमानाय बाजं दर्दर्षि। बाजम नाम अन्नम समर्पयसि, अन्नं वा दर्दसि प्रापयसि, भृशं प्रापयसि। स किलासि सत्यः, स किल निश्चयेन, किल इति विद्या प्रकर्षे निपातः, निपात प्रकरणे निरुक्ते किल इति विद्या प्रकर्षे। एवं किल तद बभूव इतिहासस्य कथनाय। स किल असि सत्यः, हे इंद्र, इदं कर्म तव कृते सत्यं वर्तते। यत्त्वं किं करोसि, यो हि यजमानः सोमाभिषं कर्म संपादयति, यो हि हविपुरोडासादीन् पचते, स दुर्धर्षस्त्वं तस्मै यजमानाय अन्नम अभिलषितं कामं वा प्रापयसि। स किलासि सत्यः, स तादृशस्त्वं सत्यः यथार्थभूतः, न काल्पनिकः इन्द्रः वर्तते इति वक्तुं शक्यते। स खलु सत्यः त्वमेव असि। वयं त इन्द्र विश्वः प्रियासः, वयं यजमानाः स्तुतिकर्तारः, वयं त इन्द्रः किल प्रसिद्धे तव प्रियासः सुवीरासः। सुवीरासः इत्युक्ते किं? सुवीराः वीरपुत्र इत्यर्थे। पुत्रादिभिः सह पौत्राः सन्तः वयं विश्वः। विश्वः इत्युक्ते किं? विश्वं च तद् अहः, सर्वम् अहः, सर्वेषु अहः सो। विश्वाः
इति प्रयोगः अन्यत्र वेदे प्राप्यते। इदानीं विश्वः इत्युक्ते किं? विश्वः विश्वं च तद् अह सर्वम् अह सर्वेषु दिनेषु प्रतिदिनं पुत्रपौत्रादिभिः सन्तः सुवीरासः वयं विदथं स्तोत्रं स्तुतिं वा वदेम ब्रूयाम। अयं भावः यस्य इन्द्रस्य विषये परोक्षेण 14 मंत्रभिः 14 मंत्रैः तो विज्ञापनं जातं। स खलु इन्द्रः ईदृशः सर्वसामर्थ्ययुतः याज्ञिकानां संरक्षकः पुत्रप्रदः धनप्रदः वज्रहस्तः सायुधः स इन्द्रः इदानीं साक्षात् भूतो वर्तते। गृत्समदः ऋषिः साक्षात्कारं कृत्वा वदति, हे इन्द्र, त्वं शृण्वते पचते दुध्र आचिदवाजं दरदर्शि स किलासि सत्यः। त्वं सत्यः सत्यः किल असि सत्यः असि यथार्थभूतः त्वमसि न त्वं काल्पनिकः। न केवलेन शब्दमात्रेण इव इन्द्रस्य स्तुतिः भवति। स खलु भगवान् इन्द्रः तु सर्वेषां पालकः वर्तते। यो हि शृण्वते पचते वाजं दरदर्शि वाजम् अन्नम् अस्मिन् संसारे सर्वेषु भोग्यपदार्थेषु अन्नस्य अदनीयस्य भोज्यपदार्थस्य माहात्म्यं विशेषेण श्रूयते। तस्मात् अयम् इन्द्रः भगवान् अत्र उपस्थितः वर्तते। तस्मात् वयं किं कुर्मः? विश्वः विश्वं च तद् अहः सर्वेषु दिनेषु सर्वम् अहः प्रियासः सुवीरासः प्रियासः सुवीरासः वीर कल्याण पुत्रैः सह पुत्रपौत्राः सन्तः। यदि यजमानस्य सन्ततिर्न वर्धते तर्हि यज्ञस्य या परंपरा ऋषिना प्रोक्ता तस्याः परंपरायाः ह्रासस्य। तस्मात् सुवीरासः प्रियासः प्रियाः कल्याणपुत्रपौत्राः सन्तः वयं सर्वेषु अहः वेदथं स्तोत्रम् आवदेम ब्रूयाम। अनेन प्रकारेण भगवतः इन्द्रस्य समग्रे सूक्ते तो विशेषेण प्रतिपादनं जातं। यदि चेत् एकैकस्य मन्त्रस्य व्याख्यान विषये तो छात्राणां कृते प्रश्नः आगच्छति, तर्हि छात्राणां दायित्वं वर्तते यत् केन प्रकारेण अस्य सूक्तस्य विज्ञापनम् अथवा परीक्षा मध्ये अस्य लेखनं कथं स्यात्। तत्र आदौ अयं मन्त्रः इयं ऋग्वेदात् इन्द्रसूक्तात् संकलिता अस्य सूक्तस्य अस्य मन्त्रस्य गृत्समदो ऋषिः तिष्ठुप् छन्दः इन्द्रो देवता इन्द्रस्तवने विनियोगः इति विनियोगं लिखित्वा अनन्तरं यः प्रयुक्तः मन्त्रः तत्र वर्तते परीक्षायां तस्य पदपाठः विधेयः। पदपाठ इत्युक्ते पदच्छेदः विधेयः यत् अस्मिन् मन्त्रे एतानि पदानि सन्ति। एकैकस्य पदस्य यः खलु अर्थः वर्तते स अर्थस्तत्र विज्ञापनीयः। अन्ते च व्याकरणस्य यदि
किंचित वैशिष्ट्यं विशिष्टं ज्ञानं छात्राणां मध्ये भवति चेत् तदपि लेखनीयं वर्तते। यत् कथम् अत्र अयं प्रयोगः आददर्शि आचित् इति सुनुवते सुधातुः लट् लकारः सत्री पचते पच धातु लट् सत्री वाजम् अन्नम् अनेन प्रकारेण व्याकरणस्यापि तत् उपस्थापनं कर्तव्यम्। तथा च व्याख्यानं यज्ञानमस्ति तेनैव ज्ञानेन तस्य मन्त्रस्य अर्थस्फोरणमपि छात्रैः अवश्यमेव कर्तव्यम्। ओम नमः शंभवाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ओम विष्णवे नमः। ओम विष्णवे नमः। ओम विष्णवे नमः।